ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषः शिवतमा शिवं बभूवते धनुः। शिवा तवतया नो रुद्रमृडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिसन्ताभिषाकसीः। यामिषुं गिरिसन्तहस्तेऽभिवर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि गुंसे पुरुषं जगतो। शिवेन वचसा त्वा गिरिसाख्यावधामसि। यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको। अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवत बभ्रुस्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं खेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अससत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्यां। याश्च ते हस्तैषवपराता भगवो वपाम्। अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे। निशीर्य शल्याणां मुकाशिवो नः सुमना भवाम्। विज्यं धनकपर्दिनो विशल्यो बाणवागुम् उताम्। अनीशन्नस्येषव आभुरस्य निसङ्गतिः। याते हेतिर्मीरुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजां। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुस्तवारे अस्मन्निधेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्मिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तताविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहिताय स्थपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो। नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः कुकुभाय निसङ्गिने एस्तेनानां पतये नमो। नमो निसङ्गिन इषुधिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमः श्रुकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो। नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो। नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमध्यो धन्वाभिभ्यश्च वो नमो। नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो। नम आयश्चद्यो विषयद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यस्यानेभ्यश्च वो नमो। नमस्वपद्यो जग्रद्भ्यश्च वो नमो। नमस्तिष्ठद्यो दावद्भ्यश्च वो नमो। नमः सभाभ्यः सभापतिभ्यश्च वो नमो। नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः।
नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उग्नाभ्यस्तृकुंहतेभ्यश्च वो नमो नमो गुस्सेभ्यो गुस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो घनेभ्यो घनपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्यः क्षुल्लकेभ्यश्च वो नमो नमो रतेभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्यो धन्वकृद्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय शेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्र्याय च सेभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय चासुरथाय च नमः सूराय चावभिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने शेषुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्थरणाय च नमः आतार्याय च लाध्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपद्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्म्यां नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमानाय च विघ्नते च नम आक्षिदते च प्रक्षिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिताम् येषां पुरुषाणाम् येषां पशूनां माभिर्मा रोमो येषां किञ्चना ममतो या ते रुद्धशिवा तनो शिवा विश्वाहवेशजीं
शिवा रुद्रस्य भेषजीतयानो मृडजीवसे इमागुं रुद्राय तवसे कपद्दिने क्षयद्वीराय प्रपरामहे मतिं यदा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनोमयस्कृतिक्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय चे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्रीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्नपतपूरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधिश देव ब्रूह्यदा च नः शर्म यच्छद्विवरः स्तुहि स्रतङ्गत्तसदैयुवानं मृगन्नभेममपहन्तु मृडाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिनो रुद्धस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तंश्वमीड्वस्तोकायतनयाय मृडयां मीडुष्टमशिवतमसि वोनः सुमना भवाम् परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वाडि तन्मसीम् अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं नीलग्रीवासितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवासितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेष्वस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकाशक्कपद्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पधां पतिरक्षय ऐलवृधा युव्युतः ये तीर्थानि प्रचरन्तु शुकावन्तो निशङ्किनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्नसीम् नमो रुद्रेभ्यो ये पृथिव्या ये अन्तरिक्षे ये दिवि येषामन्नं वातो वरुषविश्वस्तेभ्यो दश प्रासेर्दश दक्षिणा दश प्रतीशेर्दशोदीशेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टितं वो जम्भे दधामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुस्तु हि यस्विषस्वधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो ओभिर्देवमसुरन्तु वस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एष जोयगं शिवाभिवर्चनः एते सहस्रमयितुं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयुजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः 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 ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः झुम्नैर्वाजेभिरागतं वायश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे दीतिश्च मे कृतश्च मे सुरश्च मे श्लोकश्च मे सावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आदीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्तञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे पुरोगुंस च मे शरीराणि च मे जैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे वश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे सद्दा च मे जगश्च मे धनञ्च मे वशश्च मे प्रशश्च मे क्रीडा च मे मोदश्च मे
जातं च मे जनिष्यमाणं च मे सुकृतं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपतं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे दुतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञातं च मे सोश्च मे प्रसवश्च मे शीलं च मे लयश्च व्रतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे निमित्तं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्च मे सुनृता च मे पयश्च मे रथश्च मे घृतं च मे मधु च मे सग्दिश्च मे सपीतिश्च मे कृषिश्च मे पुष्टिश्च मे जैत्रं च मे औदुर्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे भौ च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे कुतुश्च मे कूयवाश्च मे अन्नं च मे कुच मे प्रेहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीसं च मे तपश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे वीरुदश्च मे ओषधयश्च मे कृष्णपत्यं च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञकल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहस्पतिश्च मे इन्दश्च मे मित्रश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्टा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे स्नौ च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षं च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे अगुंसश्च मे रश्मिश्च मेधा आभ्यश्च मेधिपतिश्च पागुंसश्च मेऽन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आसुनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च ऋतुग्रहाश्च मे तिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यज्ञश्च मे बर्हिश्च मे वेदिश्च मे विष्णियाश्च मे सुषश्च मे सवसाश्च मे ग्रावाणश्च मे स्वर्वश्च पूर्वाश्च मे दिशवने च मे ध्रोणकलशश्च मे वायुव्यानि च मे पोतवृश्च मे आधवनीयश्च मे आग्नेयेन्द्रं च मे हविर्दानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशताश्च मे वृतश्च मे सुगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे समेधश्च मे पृथिवी च मे ऋतिश्च मे ऋतिश्च मे द्यौश्च मे सक्वरैरङ्गुलयोतिश्च मे यज्ञेन कल्पन्तावृक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च व्रतं च मे होरात्रयोः दृष्ट्याम् बृहद्रतन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वस्सा च मे त्रयविच्च मे त्रयवी च मे दित्यवाच्च मे दित्यविही च मे पञ्चविच्च मे पञ्चवी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यविही च मे पष्टवाच्च मे पष्टविही च वक्षा च मे वसा च प्रसवश्च मे वेहच्च मे लड्वाञ्च मे धेनुश्च मे आयुर्यज्ञपतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञपतागश्रोत्रै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वा यज्ञेन कल्पतामात्मा यज्ञेन कल्पताय यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे शतश्च मेष्टौ च मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मेष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे शतचत्वारिंशच्च मेष्ठाचत्वारिंशच्च मे वायश्च प्रसवश्चापिजश्च कतश्च शुभश्च मोर्धा च व्यस्न्यश्चान्त्यायनस्यान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च
इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्तापदानि सगुंसद्विश्वे देवास्सोक्तवाच पृथिवीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकुं शुश्रूषेण्या आमनुष्येयभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्तिः शान्तिः शान्तिः।